ॐ श्री परमात्मने नमः। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देही। नरः मनीषु जीर्णानि पर्णजल्यने वासांसि वस्त्रसर्वै विहाय उपेक्षकोर्णो यथा खंचप्रकारिकी अपराणि नवानि वग्गळे नवे जानसिले वस्त्र गृह्णाति स्वीकार करता धारण करता तथा हेचे प्रकारी देही देहाचे अभिमानी जानसिले आत्मा नालाय जीवु जीर्णानि पर्णजल्लेने शरीराणि शरीर सर्वै विहाय उपेक्षा कोर्णु अन्यानि वग्गळे नवानि नयसिले शरीराक संयाति धारण करता प्रापिजप्ताम। ओम।